सिवाभ्यास्परा सृष्टुराभ्या नगेन्द्र कन्या वृषकेतना नमो नमः शंकर पार्वती नमस्वाभ्या सरसोत्सवाभ्या नमस्कृताभीष्टवरप्रदाभ्याम् नारायणेनाचितपादुकाभ्याम् नमो नमः शङ्करपार्वतीभ्याम् नमः शिवाभ्यां वृषवाहनाभ्याम् विरिञ्चिविष्मिन्द्रसुपूजिताभ्याम् विभूतिपाटी रविलेपनाभ्या नमो नमः शङ्करपार्वतीभ्याम् नमः शिवाभ्याम् जगदीश्वराभ्याम् जगत्पतिभ्याम् जय विग्रहाभ्याम् जम्भारिमुख्यैरभिवन्दिताभ्याम् नमो नमः ना शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् परमौषधाभ्याम् पञ्चाक्षरी पञ्जररञ्जिताभ्याम् प्रपञ्च सृष्टिस्थितिसंहृताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्त हृदम्भुजाभ्याम् अशेष लोकैकहितङ्कराभ्याम् नमो नमः ना शङ्करपार्वतीभ्यां नमः शिवाभ्यां कलिनासनाभ्याम् कङ्कालकल्याणवपुथराभ्याम् कैलासशैलस्थितदेवताभ्यां नमो नमः ना शंकर पार्वती भ्याम नमः सिवा भ्याम आशुभाव पहाभ्याम असेशलोकाय नमो नमः शंकर पार्वती भ्याम नमः शिवाभ्याम् रथवाहनाभ्याम् रवीन्दु वैश्वानरलोचनाभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् जटिलम्धराभ्याम् जरामृतिभ्याम् च विवचिताभ्याम् जनार्दनाब्जोद्भव पूजिताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् विषमे क्षणाभ्याम् बिल्वच्चदा शोभावती शान्तवती स्वराभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् पशुपालकाभ्याम् जगत्त्रयी रक्षण बद्धृ हृद्भ्याम् हुरुद, समस्त देहासुरपूजिताभ्याम् नमो नमः शङ्कर पार्वतीभ्या स्तोत्रम् त्रिसन्ध्यम् शिव भक्त्या पटे द्वादशकम् नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति श्रीमच्छङ्कराचार्यकृत श्री, श्री उमामहेश्वरस्तोत्रम् सम्पूर्णम्